ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ओम शांति शांति शांतिः वर्णस्वरः सामसन्धानः सहनौ यशः सहनौ ब्रह्मवत्ससं अदादस्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिजौदिशमधिविद्यमधिप्रजमध्यात्मं सन्धिः वायुसन्धानं अग्निपूर्वरूपम् आदित्य उत्तररूपम् आवसन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्देवासुत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धिरोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यभिप्रजम् अथाध्यात्मम् अधराहणपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति महासघुञ्जिताः य एवमेधामहासघुञ्जिता व्याख्याता वेद सन्दीयते प्रजया वसुभिः ब्रह्मवर्चसेनान्नाद्येन सुबद्धेन लोकेन यच्छन्दसां वृषभो विश्वरूपः छन्दोभ्यो समुदात् सम्बभूव समेन्द्रो मे विसर्जनम् जिह्वा मे मधुमत्तमा कर्णाभ्यामूलिविसृभाय आवहन्ति विदन्वाना पूर्वाणासीदमात्मनः वासागुंसिममकावच्च अन्नपानेन सर्वदा ततो मे श्रियमावह लोमसां वसुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोचने सानि स्वाहा श्रेयान्वस्य सोसानि स्वाहा तन्वावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रसागे निपठाकं द्वयं रुजे स्वाहा यथा प्रवदायन्ति यथा मास अहर्जरम् एवं मां ब्रह्मचारिणः दादरायन्तु सर्वतः सुपरिदिमायेनास्तिस्रो व्याहृदयः आसामुखद्वैताञ्च धृतिं महासमस्य प्रभेदयते महेदि तद्ब्रह्म स आत्मा सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते पूर्वाणि ज्योतिषंसि महीयन्ते पूर्णिदिवारुसः भुवैति सामानि सुपरिधि यजोपुंसि महीति ब्रह्मै प्राणः भुव इत्यपानः सुपरिधि व्यानः मह इत्यन्नौ अन्येन वाव सर्वे प्राणा महीयन्ते सर्वेऽस्मै देवा बलिमा वहन्ति स एषोऽन्तर्हृदयः सम्पदे सेन्द्रयोनिः यत्रासौ केशान्तिर्निवर्तते यवोक्यशीर्षकबाले भूरित्यग्नौ प्रतिष्ठति भुवैति वायौ सुवरित्यादित्ये मगैति ब्रह्मणि आप्नोति स्वराज्यम्
आप्नोति मनसस्पतिः वाक्पतिः चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः इति प्राचीन योग्यो वास्व पृथिव्यन्तरिक्षं दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणो व्यानो वानो वानः समानः चक्षुश्रोत्रं मनोवाक् वक्सर्ममागुं चक्षुस्नावास्ति मज्जा एतदधि विजाय ऋषिरवोचत् पान्तं वा इदगुं सर्वः पाङ्केनैव वाञ्चक् शृणोति एतदनुगृह्यभ्यो श्रावयेत् श्रावयन्ति ओमिति सामानि गायन्ति ओं सोमिति शस्त्राणि सकुंसन्ति ओमित्यस्वर्घ्यो प्रतिगृहं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमञ्जानाति ओमिति ब्राह्मण प्रवक्षन्नाह ब्रह्मोपाप्नवानि ब्रह्मैवोपाप्नोति ऋतवचने च स्वाध्याय प्रवचने च अग्नियस्य स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च अदितयस्य स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजादिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवचागाधीतरः तपैति तपो नित्यभौरुदृष्टिः स्वाध्याय प्रवचने एवेति नामो मौद्गल्यः तद्दितपस्तद्दितपः अहं भृष्टक्षरेरिव कीर्तिभृष्टं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि सुमेधा अमृतोक्षिरः इति तिर्सङ्गोर्वेदानिर्वचनं वेदमनुज्ञाचार्यो देवासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमतः अनमावृत्य प्रजातन्तुं माभ्यसेत्सिः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भोग्यैन प्रमदितव्यं स्वाधव्यं मातुदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुसैन्यानि तानि द्वयोमास्यानि नो इतराणि एकेषास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां दयासनेन प्रच्वदितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं क्रिया देयं क्रिया देयं संविदा देयम् अदयदिदे कर्म विचिकित्सा वा वृद्धविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्जिनः युक्ता अयुक्ताः अलुक्षा धर्मकामाः स्युः अयुक्ताः अलुक्षा धर्मकामाः स्युः यदा देशेषु वद्भेदन् तदा तेषु वद्भेदाः एषः देशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवं वैदनुवाक्यं सन्नो मित्रशंवर्णः सन्नो भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ऋतमवादिशं सत्यमवादिशम् ओम शांति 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 எப்போ முடியுதோ அப்படிதான்.